वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराणां भुजं पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। ब्रह्मसूत्रभाष्यरत्ने चतुर्थाध्यायस्य द्वितीये पादे षष्ठम् अधिकरणं वागादिलयाधिकरणम् तानि परे तथा ह्याः अविभागो वचनात् इति सूत्रद्वयात्मकम् इदम् अधिकरणम्। तस्य सर्वप्रथमं पारायणं पूर्वत्र प्राणेन्द्रियसहितस्य जीवस्य तेजोपलक्षितेषु भूतेषु लयः उपपादितः इह तेजः परस्यां देवतायाम् इति श्रूयमाणो यो भूतान्तरसृष्टस्य प्राणेन्द्रियसहितजीवयुक्तस्य तेजसः परस्यां देवतायां लयः स किं स्वरूपलयः उत विभागापत्तिमात्रमिति संशयः उपादानकारणत्वात् परदेवतायां तस्य स्वरूपलयः इत्येव युक्तमिति पूर्वपक्षे प्राप्ते सिद्धान्तयति अविभागो पृथग्भावापत्तिमात्रमिति तथा हि तदेवोपादयति विदुषः भ्रान्तिवेलायां विद्यासामर्थ्यात् अविभूआविर्भूते परे परदेवता परपर्यायभूते परब्रह्मणि तानि जीवपरिष्वक्तानि वागादीन्द्रियाणि भूतानि च पृथग्व्यवहारानर्हतया सम्पद्यन्ते न तु स्वरूपेण लीयन्ते इत्याह श्रुतिः तेजः परस्यां देवतायामिति। नन्वस्याः सम्पत्ति नन्वस्या सम्पत्तिशब्दानुपलम्भात् कथमेवं निर्णीयते इति चेत् तत्र हेतुमः वचनादिति तेजः परस्यां देवतायामिति उत्तरवाक्येऽपि वाङ्मनसि सम्पद्यते इति पूर्ववाक्यात् सम्पत्तिशब्दानुषङ्गात् संसर्गमात्रवाचकस्य एकस्य सम्पत्तिशब्दशब्दस्य अर्थान्तरत्वे प्रमाणाभावाच्च एवन्निर्णयः एवञ्च सति सुषुप्तिप्रलययोः यथा अन्तर्यामिणा सह सम्पत्त्या सुखदुःखोपभोगमाभोगम् अविभोग अभोगम् अविश्रामः तथा उत्क्रान्तिवेलायामपि मनःप्रभृतिवत् तस्य वृत्तिलयरूपविश्रामः एव इति तात्पर्यम् इति वागादिलयाधिकरणम्।